श्री गणेश अथर्वशीर्ष स्तोत्र पाठ अत्यंत पवित्र और वेद सम्मत स्तोत्र। गणेश जी के ब्रह्म रूप का वर्णन। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं धर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम्। ऋतं वदिष्यामि सत्यं वदिष्यामि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम्। अवपूर्वात्तात् अवदक्षिणात्तात् अवपृष्ठात्तात् अवोत्तरात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम्। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुः त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरम्। गणादिं पूर्वम् उच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तहमनुस्वरूपम्। गकारः पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारः शान्त्यरूपम् बिन्दुरुत्तररूपं नादः सन्धाः संहिता सन्धिः सैषा गणेश विद्या गणकर्षि निःसृद्गायत्री छन्दः गणपतिदेवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजम्। रक्तं लम्बोदरं शूर्पकरङ्कं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम्। भक्तानुकम्पिनं देहि जगत्कारणं च्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। एव
त्वं ध्यानं सदा युञ्जात् योगी। नमो व्रातपते नमो गणपते नमः प्रमथपतये नमस्ते लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एते तथर्षीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात्रमुच्यते सारमतीयानो दिवसत्रतं पापं वाशतु प्रातर्दियानुरात्रिभिः पातं वाशयति सायं प्रातः कयुञ्जानुपातौ पापो भवति सर्वज्ञादीयानुपविघ्नो भवति कर्मार्थकामोक्षं च